द्रोण पृथिवी अर्जुन भीमदूतो यः कर्णधारः शकुनीश्वरस्य दुर्योधनो भीष्म युधिष्ठिरः सह पायात् विराट उत्तरगोऽभिमन्युः। पंचरात्रं नाम भासस्य एकं नाटकम्। अत्र त्रयः अंकाः सन्ति। मूल महाभारते यो विषयः नास्ति तादृशः अत्र प्रस्तूयते। मूल महाभारते दुर्योधनः कदापि राज्यार्थं पांडवेभ्यो दातुं सिद्धो भवति, किन्तु अस्मिन् नाटके दुर्योधनः प्रतिज्ञानुसारेण अर्धराज्यं ददाति पांडवेभ्यः इति सूच्यते। सर्वमपि कवेः कल्पना विशेषः इत्येव प्रतिभाति। तत्र सूत्रधारेण आदिमं पद्यं नान्द्यन्ते एवं प्रस्तूयते। द्रोणः पृथिव्यर्जुन भीमदूतो यः कर्णधारः शकुनीश्वरस्य दुर्योधनो भीष्म युधिष्ठिरः सह पायात् विराट उत्तरगो अभिमन्यु। अत्र अस्मिन् नाटके यानि यानि पात्राणि तेषां सर्वेषां नामानि कथितानि। द्रोणः, अर्जुनः, भीमः, कर्णः, शकुनिः, दुर्योधनः, भीष्मः, युधिष्ठिरः, विराटः, उत्तरः विराटस्य पुत्रः अभिमन्युः इति एतेषां पात्राणां नामानि अत्र सूचितानि। यदा एतेषां शब्दानाम् अवयवार्थः दृश्यते, व्युत्पत्त्यनुगुणः अर्थः, तदा एते शब्दाः भगवतः विष्णोः भवन्ति। कर्णधारः शकुनीश्वरस्य इति वर्तते। तत्र शकुनिः गरुडः पक्षी, शकुनीश्वरः गरुडः, तस्य कर्णधारः इति नाविकः इत्यर्थः भवति। अतः विष्णुरेव तत्र कथ्यते। अभिमन्युः मन्युः यज्ञः, यः यं प्रति सर्वे यज्ञाः क्रियन्ते तादृशः विष्णुः इत्यर्थः भवति। उत्तरगः इति उत्तरां स्थितिं प्रति सदा गच्छति इति उत्तरगः इत्यर्थः ग्राह्यः। दुर्योधनः इत्यस्य दुःखेन योद्धुं शक्यं येन सह इति दुर्योधनः इति भवति। एवं युधिष्ठिरादिशब्देषु अवयवार्थः यदा गृह्यते तदा विष्णोः विशेषणं भवति एकैकमपि पदम्। एवं आदिमं पद्यम् अत्र दृश्यते। ततः सूत्रधारः एवमार्यमिश्रान् विज्ञापयामि। अये किन्तु खलु विज्ञापनव्यग्रे शब्दैव श्रूयते अंगा पश्यामि इत्युक्त्वा तदा नेपथ्ये शब्दः दृश्यते, श्रूयते शब्दः अहो गुरुराजस्य यज्ञसमृद्धिः इति भवतु विज्ञातम् इति सूत्रधारः। सर्वैरन्तःपुरैः सार्धं प्रीत्या प्राप्तेषु राजसु यज्ञो दुर्योधनश्चैषः गुरुराजस्य वर्तते। एवञ्च अत्र दुर्योधनः धर्मानुयायी, यज्ञान् करोति, धर्मसाधनं करोति इति तस्य बुद्धेः परिवर्तनं दृश्यते। इति कृत्वा सूत्रधारः निष्क्रान्तः भवति। तदनन्तरं तत्र विष्कम्भकः
विष्कम्भकः इति द्वारस्य बन्धनाय यदुपयुज्यते तस्य विष्कम्भः इति नाम। एवं मुख्य अङ्कस्य प्रारम्भात् पूर्वं यत् वर्तते सः विष्कम्भकः इति प्रायशः तस्य नाम जातं। तत्र त्रयः ब्राह्मणाः आगत्य सर्वेपि अहो कुरुराजस्य यज्ञसमृद्धिः इति वदन्ति। एकैकोऽपि यज्ञस्य वर्णनां करोति। द्विजोच्छिष्टैरन्नैः प्रकुसुमितकाशा इव दिशः हविर्धूमैः सर्वैः कृतकुसुमगन्धाः तरुगणाः मृगैः तुल्याः व्याघ्राः वधनिभृतसिंहाश्च गिरयः नृपे दीक्षां प्राप्ते जगदपि समं दीक्षितमिवाय। नृपे दुर्योधने यागदीक्षां स्वीकृतवती प्रपञ्चे यद्यद्वर्तते तत्सर्वमपि यागदीक्षितमिव भाति इति। कथमिति चेत् बहवः द्विजाः तत्र अभुञ्जत भोजनम् अकुर्वन्। अतः तैः यदुच्छिष्टं त्यक्तं सर्वत्र अन्नस्य तेन सर्वाः दिशः प्रफुल्ल कुसुमित काशाः इव। काशाः इति पुष्पविशेषः श्वेतवर्णः। अतः यदा अन्नं त्यक्तं तथा तत्र कुसुमितकाशाः इव दिशः भान्ति। एवं सर्वत्र हविर्धूमः प्रसृतः। अतः कुसुमगन्धाः ये भवन्ति लोके, कुसुमानां गन्धविशेषः भवति। इदानीं कोऽपि गन्धः न ज्ञायते, सर्वत्रापि हविर्धूम एव प्रसृतः, हविषः एव गन्धः अनुभूयते। अपि च व्याघ्राः अपि, हिंस्राः व्याघ्राः अपि इदानीं मृगैः तुल्याः हरिणैः समानाः वर्तन्ते, कस्यापि हिंसां न कुर्वन्ति। वधनिभृत सिंहाश्च गिरयः। गिरिषु सिंहाः, तत्र गुहासु सिंहाः तिष्ठन्ति, न कस्यापि हानिः भवति। अतः सर्वमपि समग्र प्रकृतिः यज्ञदीक्षां स्वीकृतवती इव भाति इति वदति। एवमेव ब्राह्मणाः वदन्ति, सम्यक् भवानाः तृप्तो अग्निः हविषाम् अरोत्तमसुखं हविषा अमरोत्तमसुखं तृप्ताः द्विजेन्द्राः धनैः। अग्निः तृप्तः, सम्यक् हविः तत्र प्रक्षिप्तमिति अग्निदेवः इदानीं तृप्तः वर्तते। एवं द्विजेन्द्राः ब्राह्मणाः अमरोत्तमसुखं प्राप्य धनैः तृप्ताः। दक्षिणाः सम्यक् दत्ताः, अतः तृप्ताः। पक्षिगणाश्च गोगणयुताः ते नराः सर्वशः। सर्वत्रापि नराः गोगणयुताः। राजा तेभ्यः गवान् गणानेव ददौ, अतः कारणात् गोगणयुताः। कृष्टं सम्प्रति सर्वतो जगदिदं गर्जन् नृपे सद्गुणैर् एवं लोकम् उदारुरोह सकलं देवालयं तद्गणैः। एवं सर्वे जनाः तृप्ताः सन्ति। यदा नृपः सद्गुणैः गर्जति तदा सर्वमपि लोकं देवालयवत् अत्र भाति। इमे अत्र भवन्तो द्विजातयः राज्ञां वेष्टनपट्ट घृष्टचरणाः श्लाघ्यप्रभूतश्रवाः वार्धक्येऽपि अभिवर्धमाननियमाः स्वाध्यायशूरैर्मुखैः विप्राः यान्ति। विप्राः ब्राह्मणाः, राजानः विप्राणां पादं शिरसा स्पृशन्ति। अतः वेष्टनपट्टं यद्वर्तते तादृशपट्टेन
ब्राह्मणानां चरणाः घृष्टाः इव मार्जिताः इव वेष्टनपट्टघृष्टचरणाः श्लाघ्यप्रभूतश्रवाः तेषां श्रवणम् इदानीं श्लाघ्यं वर्तते। वार्धक्येपि अभिवर्धमाननियमाः सर्वान् नियमान् अनुसरन्ति ब्राह्मणाः। स्वाध्यायशूरैर्मुखैः मुखैः तेषां वदनैः ब्राह्मणानां वदनानि वेदाध्ययने शूराणि न अन्यत्र। स्वाध्यायशूरैर्मुखैः विप्राः यान्ति वयः प्रकर्ष शिथिलाः। यद्यपि तेषां वयः अधिकं जातम् अतः तेषां देहः शिथिलः तथापि यष्टि त्रिपादक्रमाः हस्ते एकां यष्टिं धारयन्ति। अतः त्रिपादक्रमाः भगवता दत्तौ द्वौ पादौ इदानीं तृतीयः पादः यष्टिरूपः अतः त्रिपादक्रमाः शिष्यस्कन्धनिवेशिता अञ्चितकराः। गमनं कर्तव्यं स्वयं गन्तुं न शक्यते वृद्धाः अतः शिष्याणां स्कन्धे एकं हस्तं निक्षिप्य पृष्ठात् गच्छन्ति। शिष्यस्कन्धनिवेशिताञ्चितकराः जीर्णाः गजेन्द्रा इव यान्ति। भो भो माणवकाः माणवकाः बालकाः हे बालकाः अनवस्थिते अवभृतस्थाने न खलु तावत् अग्निः उत्सृष्टव्यो भवद्भिः। अवभृतस्थानम् इति यज्ञान्ते क्रियमाणं स्नानं। यज्ञस्य समाप्तिवेलायां यत् स्नानं क्रियते तस्य अवभृतस्नानम् इति। थकारः महाप्राणः अवभृतस्नानम् अवभृतस्नानम् इति तदेव इदानीं न परिपूर्णम्। इदानीम् अग्निम् उत्स्रष्टुं प्रयतन्ते। तत्र सम्प्रदायः कः इति चेत् यज्ञार्थं यज्ञशाला तृणादिभिः निर्मीयते। तत्र नारिकेलवृक्षस्य शाखाः भवन्ति खलु तादृशशाखाभिः तृणैः यज्ञशाला निर्मीयते। तत्र यज्ञहोमादिः प्रवर्तते। यज्ञः यदा परिपूर्णो भवति तत्र अग्निः अर्प्यते। सर्वा यज्ञशाला भस्मसात् भवति। यज्ञस्य अन्ते तत्र न अवशिष्यते। अतः माणवकाः बालकाः सन्ति खलु तेषाम् अग्नि अर्पणे महा उत्साहः। अतः न कर्तव्यम् इति भो भो माणवकाः अनवस्थिते अवभृतस्नाने न खलु तावत् अग्निः उत्सृष्टव्यो भवति। आधिक दर्शितमेव तावत् वटुचापलं तत्र वटवः चपलाः अतः तादृशचापलेन अग्निं तत्र प्रक्षिपन्ते। दर्शितमेव वटुचापलम् एषा दीप्तैकयूपा कनकमयभुजेव आभाति वसुधा। यूपः इति वर्तते। तत्र पशुबन्धनाय उपयुज्यमानः स्तम्भः यूपः इति कथ्यते। तादृश यूपस्य अग्निस्पर्शेन सः यूपः दीप्तः। दीप्तैकयूपा वसुधा कनकमयभुजेव आभाति। यदा अग्निज्वाला उपरि गच्छति अग्नेः वर्णः कनकवर्णः भवति। अतः वसुधा भूमिरेव स्वभुजम् उत्क्षिपति इति तथा भाति इति। दीप्तैकयूपा कनकमयभुजेव आभाति वसुधा। चैत्याग्निः लौकिकाग्निं द्विजैव वृषलं पार्श्वे न सहते। चैत्यं नाम यज्ञप्रदेशः। तादृशप्रदेशे यः पवित्रः अग्निः वर्तते सः लौकिकाग्निं न सहते। चैत्याग्निः लौकिकाग्निं द्विजः वृषलम् इव। वृषलः इति संस्कारहीनः कथ्यते। वृषलः इति वृषलं पार्श्वे न सहते। नात्यर्थं प्लुष्टपृष्ठा हरितकृशतया
वेदी परिवृता अत्यर्थम अत्र प्लुष्टपृष्ठा प्लुष्टा इति दग्धा इत्यर्थः प्लुषदाहे इति धातु तस्मात् तत्प्रत्यये प्लुष्टरूप इति रूपं भवति प्लुष्टपृष्ठा हरितकुशतया तत्र कुशास्तु हरिद्वर्णाः वर्तन्ते अतः वेदी न परिवृता तत्र कुशाः बहवः सन्ति इति कारणात् प्राग्वंशं चैष धूमो गजैव नलिनीं फुल्लां प्रविशति इदानीं धूमः प्रविशति यदा एकत्र अग्निः उत्पद्यते तदा धूमः सर्वत्र प्रसरति धूमस्य वर्णः गजस्य वर्णस्य समानः अतः यदा धूमः प्रविशते गज इव धूमः प्रविशति इति वर्णयति प्राग्वंशं चैष धूमो प्राग्वंश इति यज्ञशालायाः नाम प्राग्वंशं चैष धूमो गजैव नलिनीं फुल्लां प्रविशति फुल्लां नलिनीं यथा गजः प्रविशति तथा अयं धूमः तत्र प्रविशति इति एवमेतत् अग्निरग्निभयादेव भीते निर्वास्यते द्विजैः कुले व्युत्क्रान्तचारित्रे ज्ञातिर्ज्ञातिभवादिव यस्मिन् कुले चारित्रं व्युत्क्रान्तं चारित्रं भग्नं तत्र ज्ञातिः ज्ञातिभयादिव अन्यान् निवारयति एवमेव अत्र चैत्यः अग्निः यज्ञाग्निः लौकिकाग्निभयात् सः अत्र न आगच्छतु इति कृत्वा द्विजैः निवार्यते पूर्वमेव वटवः लौकिकाग्निं तत्र प्रापितवन्तः इति शकटी च घृतापूर्णा सिच्यमानापि वारिणा नारीव उपरतापत्य बालस्नेहेन दह्यते तत्र काचित् शकटी अल्पः शकटः शकटी इति कथ्यते आङ्ग्लभाषायां नावेल् नावेलेट् तथा अत्र शकटः शकटी इति अत एव मृच्छकटिकम् इति नाटके बालैः क्रीडायै उपयुज्यमानः शकटः शकटी इति कथ्यते मृच्छकटिका इति अतः शकटी च घृतापूर्णा तत्र घृतस्य आनयनार्थं तत्र रक्ष्यते शकटी सा वारिणा सिच्यमाना अपि ब्राह्मणाः तां शकटीं रक्षितुम् अग्निः न प्रसरतु इति वारिणा सिच्यते तथापि उपरतापत्या नारी इव उपरता इति मृता मृतापत्या नारी इव बालस्नेहेन दह्यते तत्र स्नेहशब्दस्य अर्थद्वयं स्नेहः मैत्री इति एकः अर्थः तैलम् इति अन्यः अर्थः स्नेहशब्दस्य तैलम् इत्यर्थः अतः बालस्नेहेन दह्यते इति सा नारी बाले विद्यमानेन स्नेहेन मैत्र्या दह्यते अत्र शकटी बालस्नेहेन अल्पेन तैलेन वर्तमानेन दह्यते सम्यक् भवानाः एतां चक्रधरस्य धर्मशकटीं दग्धुं समभ्युद्यतो दर्भे शुष्यति नीलशाद्वलतया वह्निः शनैर्वामनः वातेनाकुलितः शिखापरिगतः चक्रं क्रमेणागतः नेमी मंडल मंडली कृतवपुः सूर्यायते पावकः चक्रधरस्य विष्णोः धर्म शकटीं दग्धुं समभ्युद्यतः अयम् अग्निः दर्भे तत्र सति शुष्यति अल्पः भवति नीलशाद्वलतया तत्र शाद्वलम् इत्यस्य तृणमयी भूमिः इत्यर्थः यत्र तृणानि बहूनि रोहन्ति तादृशी भूमिः शाद्वलम् इति कथ्यते तथा च नीलशाद्वलतया
वह्निः शनैः वामनः जातः वातेन आकुलितः वातः यदा वाति तदा अग्निः आकुलितः भवति शिखा परिगतः चक्रं क्रमेणागतः नेमीमण्डलमण्डलीकृतवपुः सूर्यायते पावकः यदा तु अग्निः वर्धते तदा सूर्यायते सूर्य इव आचरति सूर्यायते सूर्यायते पावकः इदमपरं पश्य वल्मीकमूलाद्दहनेन भीताः तत्कोटरे पंच समं भुजंगाः समं विपन्नस्य नरस्य देहात् विनिसृताः पंच यथेन्द्रियाणि वल्मीकः एंट हिल इति आंग्लभाषायां कथ्यते वल्मीकः वाल्मीकिः वल्मीकादेव उद्भूतः इति ब्रूमः वल्मीकमूलात् अग्निः प्रसृतः इति कृत्वा तदन्तः स्थिताः सर्पाः एकदा उपरि आगच्छन्ति तत्र पञ्चरन्ध्राणि वल्मीकस्य पञ्च सर्पाः एकदा बहिः आगताः अतः वर्णयति यथा विपद्ग्रस्तस्य मनुष्यस्य देहात् पंच इंद्रियाणि चक्षुः श्रोत्रं रसना त्वक् इतिवत् एतानि पंच इंद्रियाणि यथा बहिः गच्छन्ति तथैव पंच सर्पाः वल्मीकात् बहिः आगच्छन्ति समं विपन्नस्य नरस्य देहात् विनिसृताः पंच यथा इंद्रियाणि इदमपरं पश्येतां भवन्तौ एतदपि दृश्यतामिति दह्यमानस्य वृक्षस्य सलिलेन मखाग्निना कोटरान्तरदेहस्थाः खगाः प्राणा इवोद्गताः एकः वृक्षः दह्यते अग्निः सर्वत्र प्रकृतः अतः वृक्षोपि दह्यते तस्य वृक्षस्य कानिचित् कोटराणि भवन्ति तादृश कोटरेषु पक्षिणः वसन्ति नीडं कृत्वा इदानीम् अग्निः आगतः इति सर्वे पक्षिणः उद्गताः उपरि गताः तदर्थं वदति दह्यमानस्य वृक्षस्य सानिलेन मखाग्निना कोटरान्तरदेहस्थाः खगाः प्राणा इव उद्गताः यथा दह्यमानस्य शरीरस्य प्राणाः उपरि गच्छन्ति तथा अस्य वृक्षस्य दहने जाते कोटरेषु स्थिताः पक्षिणः गच्छन्ति उपरि गच्छन्ति एवमेतत् शुष्केणैकेन वृक्षेण वनं पुष्पितपादपं कुलं चारित्रहीनेन पुरुषेणैव दह्यते तत्र अतीव श्रेष्ठः वृक्षः भवति तेन वनं पुष्पितपादपं वनं पुष्पिताः पादपाः यस्मिन् तत् वनं पुष्पितपादपं बहुव्रीहि समासः तादृश पुष्पितपादपमपि वनं शुष्केण एकेन वृक्षेण एकः वृक्षः शुष्कः भवति तस्य अग्निः जायते तदानीं समस्तं वनमपि दह्यते कथमिति चेत् चारित्रहीनेन दुष्टचरित्रेण एकेन पुरुषेण यथा समस्तं कुलं दह्यते तथा वनं सवृक्षक्षुपगुल्ममेतत् प्रकाममाहारमिवो बभुज्य कुशानुसारेण हुताशनोऽसौ नदीम् उपस्पृष्टुमिवावतीर्णः तत्र वृक्षाः सन्ति क्षुपाः सन्ति गुल्मानि सन्ति ये तस्मात् सवृक्ष क्षुपगुल्मम् एतत् वनं प्रकामं यथेच्छम् आहारमिव उपभुज्य
यथा वयम् आहारं भुञ्ज्महे एवं अग्निः वनं भुङ्क्ते। तस्मात् एवम् उपभुज्य भोजनानन्तरं वयं किं कुर्मः? आचमनं कर्तव्यं भोजनानन्तरम् इति कृत्वा काञ्चित् नदीं गत्वा तत्र नद्याः जलेन उपस्पर्शम्। उपस्पर्शः इत्यस्य कोऽर्थः? उपस्पर्शस्त्वाचमनम् इत्यपरः। उपस्पर्शः आचमनम्। अप उपस्पृश्य इत्यस्य आचमनं कृत्वा इत्यर्थः। न केवलं स्पर्शनम्, आचमनं कृत्वा इत्यर्थः। तस्मात् भोजनानन्तरम् आचमनं कर्तुं गच्छामः खलु, तथा अयम् अग्निः वनं सर्वं भुक्त्वा इदानीं कुशानुसारेण नद्याः समीपं गतः उपस्पर्शं कर्तुमेव। कुशानुसारेण हुताशनोऽसौ नदीम् उपस्पृष्टुमिव अवतीर्णः। एषः गतो वृक्षाद् वृक्षं विततकुशचीरेण दहनः कदल्या विप्लुष्टं पतति परिणामादिव फलम्। असौ चाग्रे तालो मधुपटलचक्रेण महता चिरं मूले दग्धः परशुरिव रुद्रस्य पतति। वृक्षात् वृक्षं गच्छति अग्निः। एकत्र अग्निः आरब्धः, वृक्षात् अस्माद् वृक्षात् अन्यं वृक्षं गच्छति। वृक्षाद् वृक्षं गत्वा विततकुशचीरेण, कुशाः एव चीररूपेण वल्कलरूपेण दृश्यन्ते, तादृशकुशचीरेण दहनः इत्यस्य अग्निः इत्यर्थः। दहनः गच्छति, तदल्याः फलं विप्लुष्टं परिणामादिव पतति। तत्र फलं भवति अग्नेः स्पर्शात्। इदानीम् अपक्वं, तथापि पक्वमिव इदानीं पतति अग्निस्पर्शात्। असौ च अग्रे तालः, तालवृक्षः वर्तते। मधुपटलचक्रेण महता चिरं मूले दग्धा पतति। तालवृक्षः महान्, तत्र मधुपटलं वर्तते। मधुपटलं नाम बी हैव इति कथ्यते। तत्र मधुकराः तादृशं पटलं निर्मान्ति। तादृश पटलेन साकम् अयं महान् वृक्षः मूले दग्धः। यदा मूले दग्धः तदा वृक्ष एव पतति। तस्य उपमा दीयते, परशुरिव रुद्रस्य पतति। रुद्रस्य परशुः राक्षसान् संहर्तुं यथा पतति तथा सहसा पतति अयं वृक्षः। परशुरिव रुद्रस्य पतति। अन्त सत्पुरुष रोषैव प्रशान्तो भगवान् हुताशनः। एते ब्राह्मणाः पश्यन्ति, सः हुताशनः, सः अग्निः हुतम् अश्नाति इति हुताशनः। हुतम् अशनं यस्य सः हुताशनः। हुताशनः भगवान् इदानीं सुदैवात् प्रशान्तः। एतदग्निर्बलं नष्टम् इन्धनानां परीक्षयात् दानशक्तिरिवर्यस्य विभवानां परीक्षयात्। अग्निः महता रभसेन ज्वलति, किन्तु यदा तत्र इन्धनं नास्ति तदा अग्निः स्वयं शाम्यति। तस्य उपमां ददाति कश्चन आर्यः दानशूरः, समस्तमपि ददाति, विभवानां परीक्षयः जातः, तस्य सम्पत् नष्टा, इदानीं सम्पत् नास्ति। सः किं करोति? स्वयं शाम्यति।
एवमेव अग्निः इंधनानां परीक्षयात् शाम्यति शान्तः। सुरुग्भाण्डम् अरणीं दर्भान् उपभुङ्क्ते हुताशनः व्यसनित्वान् नरः क्षीणः परिच्छदमिवात्मनः। तत्र अन्यत् सर्वं दग्धं यज्ञार्थं सुरुक् सुरुवः भाण्डम् इति तत्र भवन्ति। यज्ञ पात्राणि कथ्यन्ते सुरुक् सुरुवः इत्यादि अरणी अरणिः इति। एतत् सर्वमपि दर्भानपि अग्निः उपभुङ्क्ते अन्ततः तदेव अवशिष्टमिति तदपि उपभुङ्क्ते। तथा कथमिति चेत् व्यसनी यूतं मद्यपानं धूमपानम् इत्यादि व्यसनमिति कथ्यते। तादृश व्यसनवान् व्यसनी, यस्य व्यसनं भवति सः व्यसनी। तादृश व्यसनं यस्य वर्तते सः प्रथमं धनं व्ययति, ततः गृहादिकं विक्रीय पानं करोति, द्यूतं करोति, तदपि नष्टम्। अन्ततः किम् इति चेत् स्वपरिच्छदमपि वस्त्रमपि विक्रीय करोति। यथा करोति तथा अयम् अग्निः वृक्षादिकं सर्वमपि दग्ध्वा इदानीं तत्र यज्ञपात्राणि यानि अवशिष्टानि तान्यपि दहति। अवनत विटपो नदीपलाशः पवनवशात् चलितैकपर्णहस्तः दवदहन विपन्न जीवितानाम् उदकमिव एष करोति पादपानाम्। नदीपलाशः, नदी एव तत्र पलाशरूपेण कथ्यते। अवनत विटपः, विटपः इति शाखा, ब्रांच इति तस्य विटपः इति नाम। विटपी इति वृक्षः, विटपाः अस्य सन्ति इति विटपी। अत्र विटपाः अवनताः भवन्ति पलाशस्य, नद्याः समीपे स्थितस्य पलाशस्य। पवनवशात् चलितैकपर्णहस्तः, पलाशस्य पर्णानि पत्राणि दृष्टानि खलु, विशालानि भवन्ति। सः चलति, चलितैकपर्णहस्तः दवदहन विपन्न जीवितानाम् उदकमिव एष करोति पादपानाम्, अन्येषां पादपानाम् उदकमिव करोति। यथा मनुष्येषु मृतेषु बन्धवः उदकं तर्पणरूपेण प्रददति, तथा अयम् अवशिष्टः एकः पलाशवृक्षः नद्याः समीपे स्थितः जलमिव ददाति। तदागम्यतां वयमपि तावत् उपस्पृशामः, वयम् उपस्पृशामः इत्यस्य आचमनं कुर्मः। पाढम् इति कृत्वा सर्वे उपस्पृश्य अये अयम् अत्र भवता कुरुराजो दुर्योधनो भीष्मद्रोणपुरस्सरः सर्वराजमण्डलेन अनुगम्यमानः इत एव अभिवर्तते। अयम् अत्र भवान् इति पाठः श्रेयान्। अत्र भवान् कुरुराजः दुर्योधनः भीष्मद्रोणपुरस्सरः, भीष्मद्रोणौ पुरस्सरौ यस्य सः भीष्मद्रोणपुरस्सरः, तौ द्वौ पुरस्तात् आगच्छतः इत्यर्थः। सर्वमण्डलेन अनुगम्यमान, अन्ये राजानः तम् अनुसरन्ति अनुगच्छन्ति, तस्य पुरस्तात् द्रोणः भीष्मश्च, एतौ एवम् आगच्छतः। इमे हि यज्ञेन भोजय महीं जय विक्रमेण रोषं परित्यज भव स्वजने दयावान् इत्येवम् आगत तथा मधुरं ब्रुवन्तः कुर्वन्ति पाण्डव परिग्रहमेव पौराः।
तत्र जनाः वदन्ति इमे जनाः यज्ञेन भोजय महीम्, यज्ञेन भोजय, यज्ञं कृत्वा ब्राह्मणान् भोजय, ब्राह्मणेभ्यः भोजनं देहि। महीं जय विक्रमेण, विक्रमेण पराक्रमेण महीं भूमिं जय। रोषं परित्यज, यः द्वेषः भवति भ्रातृषु बन्धुषु तादृशं रोषं परित्यज, दूरीकुरु। भव स्वजने दयावान्, स्वबन्धुषु कृपावान् भव। इत्येवम् आगतकथा मधुरं ब्रुवन्तः जनाः पौराः, पुरे भवाः पौराः नागराः इत्यर्थः। तादृशाः जनाः पाण्डवपरिग्रहमेव कुर्वन्ति। तत्र किं सूच्यते इति चेत् त्वमपि पाण्डवेषु द्वेषं परित्यज्य तेभ्यः राज्यं देहि। तदागम्यतां वयमपि तावत् कुरुराजं सम्भावयामः, तस्मै गौरवम् अर्पयामः। पण्डितसभा भवति, पण्डितसम्भावना, न पण्डिताः आगच्छन्ति, तेभ्यः गौरवम् अर्प्यते, सम्भावयामः। बाढं जयतु भवान् जयतु इति दुर्योधनं प्रशंसन्तः एते ब्राह्मणाः अपि गच्छन्ति। एवं विष्कम्भकः, एतादृश विष्कम्भकेन अस्माभिः ज्ञायते दुर्योधनः धर्मानुसारी सन् यज्ञं कृतवान्, ब्राह्मणेभ्यः दक्षिणां दत्तवान्, अवभृत्तस्नानं समाप्तम्। इदानीं यज्ञः परिपूर्णः, ततः एते पुरस्तात् आगच्छन्ति इति ज्ञायते। ततः प्रविशतो भीष्मद्रोणौ, दुर्योधनस्य पुरस्तात् एतौ आगतौ एतौ इति, तस्मात् भीष्मद्रोणौ प्रविशतः। द्रोणः वदति, धर्ममालम्बमानेन दुर्योधनेन अहमेव अनुगृहीतो नाम। दुर्योधनः द्रोणस्य शिष्यः। यदि शिष्यः धर्ममार्गम् अनुसरति, जनाः गुरुं प्रशंसन्ति, अस्य शिष्यः धर्मम् अनुसरति, तस्मात् धर्मम् अवलम्बमानेन दुर्योधनेन अहमेव अनुगृहीत इव। यद्यपि अहं गुरुः, तथापि यदि सः धर्ममाचरति तदा सर्वे जनाः वदन्ति अयं श्रेष्ठस्य गुरोः शिष्यः इति कृत्वा ममैव अनुग्रहः कृत इव। कुतः वदति, अतीत्य बन्धून् अवलङ्घ्य मित्राणि आचार्यमागच्छति शिष्यदोषः, बालं च पत्यं गुरवे प्रदातुः, नैवापराधोऽस्ति पितुर्न मातुः। माता पितरौ अल्पवयसं बालकं गुरोः समीपे प्रेषयतः। यदि सः बालकः दुष्टमार्गगामी भवति तदा जनाः बन्धून् न निन्दन्ति, मातापितरौ न निन्दन्ति, अपि तु गुरुमेव निन्दन्ति। गुरोः इदं कष्टम्। अतीत्य बन्धून् तान् परित्यज्य उल्लङ्घ्य मित्राणि, तस्य मित्राणां प्रभावः महान् भवति, किन्तु तत् न गण्यते। आचार्यमागच्छति शिष्यदोषः। बालं हि अपत्यं गुरवे प्रदातुः नैव अपराधोऽस्ति पितुः न मातुः। अल्पवयसं बालं पितरौ ददतः, अतः तयोः दोषः नास्ति, केवलम् आचार्यस्यैव अयं दोष इति जनः निन्दति। भीष्मः वदति, एष दुर्योधनः अवाप्य रूप्यग्रहणात् समुच्छ्रयम्
रणप्रियत्वात् अपशो निपीतवान् निषेव्य धर्मं सुकृतस्य भाजनं स एव रूपेण चिरस्य शोभते। पूर्वं किमभूत्? अयं रूप्यग्रहणात् धनग्रहणात् समुच्चयम् अवाप्य द्यूतादिना रणप्रियत्वात् पाण्डवैः साकं रणमेव करोमि, तेभ्यो राज्यं न ददामि इति रणप्रियत्वात् अयशः निपीतवान्, अकीर्तिं पीतवान्, अकीर्तिं लब्धवान्। इदानीं निषेव्य धर्मं स्वीकृत्य यज्ञं कृत्वा सुकृतस्य भाजनं भूत्वा स एव रूपेण चिरस्य बहुकालं शोभते। दुर्योधनः यज्ञं करोति, ब्राह्मणान् गौरवेण पश्यति, दक्षिणां ददाति इति जनाः सर्वे तमेव प्रशंसन्ति, अतः शोभते अयं दुर्योधनः। ततः प्रविशति दुर्योधनः, कर्णः, शकुनिश्च। दुर्योधनः वदति, कृतश्रद्धो ह्यात्मा वहति परितोषं गुरुजनो जगद्विश्वासं मे विश्वस्तं मे निवसति गुणो नष्टमयशः मृतैः प्राप्य स्वर्गो यदि कथयति एतदनृतम् परोक्षो न स्वर्गः बहुगुणम् इहैव ईश फलति। मम आत्मा इदानीं कृतश्रद्धा, श्रद्धया यज्ञं कृतवान्। गुरुजनः मम यज्ञकार्येण परितोषं वहति, सर्वे गुरवः सन्तुष्टाः। जगत् विश्वस्तं, जगति दुर्योधने विश्वासः अधिकः जातः। निवसति गुणः, अयशः नष्टम्, अकीर्तिः नष्टा। केचन जनाः कथयन्ति मृतैः जनैः अन्यत्र क्वापि लोके स्वर्गः लभ्यते इति। एतत् अनृतं, तैः कथ्यमानं न सत्यं। किं सत्यं? परोक्षो न स्वर्गः, अन्यत्र क्वापि अन्यस्मिन् प्रपञ्चे स्वर्गः भवति इति अनृतं। सः परोक्षः स्वर्गः नास्ति, इहैव अस्मिन् लोके एव बहुगुणं फलति। उत्तम यज्ञादि कार्यकरणात् सर्वे जनाः सन्तुष्टाः, प्रजाः सन्तुष्टाः, गुरुजनाः प्रशंसन्ति। इतः अधिकः स्वर्गः कोऽस्ति? अयमेव स्वर्गः। कर्णः वदति, गान्धारी मातः न्यायेन आगतमर्थम् अतिसृजता न्याय्यमेव भवता कृतम्। यत् वित्तं त्वया सम्पादितं राज्यभारेण तत् सर्वमपि यज्ञे व्ययितमिति कृत्वा भवता न्याय्यमेव कृतम्। न्यायेन आगतः अर्थः न्यायाय समर्पणीयः। कुतः? बाणाधीना क्षत्रियाणां समृद्धिः पुत्रापेक्षी वञ्चते सन्निधाता विप्रोत्संगे वित्तमावर्ज्य सर्वं राज्ञा देयं चापमात्रं सुतेभ्यः। क्षत्रियाणां समृद्धिः बाणाधीना आयुधाधीना भवति। तादृश आयुधेन शत्रून् पराजित्य एते धनं लभन्ते। किन्तु तादृशं धनं पुत्राय पौत्राय इति यः सन्निदधाति, निधिं कृत्वा रक्षति, सः वञ्चितो भवति। पुत्रेभ्यः एवं धनं न दातव्यं, न त्यक्तव्यं। किं कर्तव्यं? विप्रोत्संगे वित्तमावर्ज्य सर्वं वित्तं विप्राणाम् उत्संगे, विप्राणां समीपे उत्सृज्य दत्वा राज्ञा सुतेभ्यः चापमात्रं देयं। धनुः देयं, धनं न देयं। तादृश धनुः वर्तते चेत् ते पुत्राः
स्वयं आर्जयन्ति धनम्। धनार्जनस्य शक्तिः पुत्राय दातव्या, धनं न देयं, तत्सर्वं धर्माय विनियोजनीयम् इति कर्णः अपि एतादृशम् अद्भुतं वाक्यं वदति। सम्यगाह गंगोपस्पर्शनात् धौतकल्मषाङ्गो अंगराजः। अंगराजः कर्णः, अंगानां राजा, अंगदेशस्य राजा। अतः धौतकल्मषाङ्गः, तस्य शरीरे यद्यत् कल्मषमासीत् तत्सर्वं धौतं। कथं? गंगा उपस्पर्शनात्, गंगापानात् सर्वः दोषः दूरीभूतः। सः सम्यगाह। कर्णः वदति इक्ष्वाकु शर्याति ययाति राम बान्धातृनाभाग मृगाम्बरीशाः एते सकोशाः पुरुषाः सराष्ट्राः नष्टाः शरीरैः ऋतुभिर्धरन्ते। एते सर्वेपि महाराजाः पूर्वं बभूवुः, किन्तु तेषां राष्ट्राणि नष्टानि, तेषां धनं नष्टं, तेषां शरीरं नष्टं, किन्तु तैः क्रतवः कृताः, यज्ञाः कृताः। तस्मात् अद्यापि ते स्मर्यन्ते। ते यदि जीवन्ति तादृश यज्ञानां कारणात्। एवमेव दुर्योधनः अपि यज्ञान् कृत्वा जीवतु। सर्वे वदन्ति दुर्योधनं गान्धारी मातः यज्ञसमाप्त्या दिष्ट्या भवान् वर्धते। इदानीं वयं ब्रूमः खलु कार्ये समाप्ते सति धन्यवादाः धन्यवादाः, तथा गान्धारी मातः यज्ञसमाप्त्या दिष्ट्या भवान् वर्धते। हिंदी भाषायां बधाई इति वदन्ति, बधाई नाम वर्धापनम् इति। तस्मात् वर्धस्व वर्धस्व इति कथनमेव बधाई इति। अतः दुर्योधनः वदति अनुगृहीतोऽस्मि, भो आचार्य अभिवादये इति द्रोणं प्रति वदति। ये हि पुत्रा अयम् अक्रमः। प्रथमं द्रोणं वन्दितुं दुर्योधनः गच्छति। द्रोणः वदति अयं क्रमः न, तत्र वृद्धतरः भीष्मः वर्तते, तादृशक्रमेण वन्दना कर्तव्या। यदा तत्र द्वित्राः भवन्ति तदा वयसः आनुरूप्येण यः वृद्धतमः तस्मै प्रथमं वन्दित्वा ततः अन्यः वन्दनीयः। तस्मात् त्वया आदौ मां वन्दितुम् आगतम् अयम् अक्रमः। अथ कः क्रमः? कः पूर्वं वन्दनीयः? किं न पश्यति भवान्? स्वयं प्रत्यक्षः वर्तते भीष्मः। किं तं न पश्यसि? किं न पश्यति भवान्? दैवतं मानुषीभूतं येष तावन्नमस्यताम् अन्यायाचरितं मन्ये भीष्मम् उत्क्रम्य वन्दितुम्। अयं भीष्मः मानुषीभूतं दैवतं, साक्षात् देवता, केवलं मनुष्यरूपेण वर्तते। येष तावन्नमस्यताम्, आदौ भीष्मः वन्द्यताम्। भीष्मम् उत्क्रम्य अन्यं वन्दितुं प्रयत्नः क्रियते चेत् अन्यायाचरणम्, अन्यायाचरणं मन्ये भीष्मम् उत्क्रम्य वन्दितुम्। भीष्मः वदति न न, तेन युक्तमेव कृतं, मा मा भवान् एवं बहुभिः कारणैः अपकृष्टः अहं भवतः। भवानेव श्रेयान्, भवते एव प्रथमं नमस्कारः कर्तव्यः, त्वमेव
अर्हसि अहं भवदपेक्षया अपकृष्टः निकृष्टः भवान् उत्कृष्टः कुतः कारणं किमिति चेत् अहं हि मात्राजनितो भवान् स्वयं ममायुधं वृत्तिः अपन्नवस्तव द्विजो भवान् क्षत्रियवंशजा वयं गुरुर्भवान् शिष्यमहत्तरा वयम् अहं मातुः उदरात् जातः त्वं तु मातुः उदरात् न जातः द्रोणः इति कथ्यते द्रोणः इति पात्रविशेषः दोन्ने इति कन्नडभाषायां कथ्यते तत्र पितुः वीर्यं पतितं तत्रैव जातः इति कारणात् तस्य द्रोणः इति नाम अतः अहं तु सामान्य मनुष्यवत् मातुः उदरात् जातः त्वं तु स्वयं जातः मम आयुधं वृत्तिः मम क्षत्रियस्य आयुधं वृत्तिकारणं मम वृत्तिः एव यथा इदानीं वैद्याः स्टेथोस्कोप् इति यन्त्रं धारयन्ति वृत्तेः कारणात् तथा अहम् आयुधं धारयामि अपन्नवस्तव सः केवलं नाममात्रेण वर्तते जीवनं कर्तुं त्वया आयुधं न आश्रियते केवलम् अन्येभ्यः बोधयितुम् आयुधम् आश्रियते द्विजो भवान् भवान् ब्राह्मणः क्षत्रियवंशजा वयम् ब्राह्मणात् क्षत्रियः किञ्चित् न्यूनः क्षत्रियवंशजा वयम् गुरुर्भवान् अत्र भवान् सर्वान् बोधयितुं गुरुरूपेण आहूतः शिष्यमहत्तरा वयम् वयः किमपि भवतु नाम वयं क्षत्रियाः ब्राह्मणस्य शिष्याः तस्मात् भवानेव उत्कृष्टः अहम् अपकृष्टः तव वन्दनम् आदौ प्रथमं क्रियते चेत् युक्तमेव इति भीष्मः वदति तदा द्रोणः वदति नोत्सहन्ते महात्मानो हि आत्मानम् उपस्तोतुम् सामान्यमनुष्याणां महात्मनां च अयमेव विशेषः एतदेव अन्तरः सामान्यमनुष्याः आत्मनः कार्यं वर्णयन्ति अहम् एतत् कृतवान् तत् कृतवान् पाण्डित्यमेतत् इत्यादि महात्मानः आत्मानं स्तोतुं नेच्छन्ति तदापि आत्मस्तवं न कुर्वन्ति ये हि पुत्रा अभिवादयस्व मां तेनैव तथा उक्तम् अतः अभिवादनम् इदानीं कुरु इति आचार्य अभिवादये ये हि पुत्रा एवमेव अवभृतस्नानेषु खेदम् अवाप्नुहि तव शरीरस्य श्रमः कथं भवेत् इति चेत् यज्ञकरणेन भवेत् अवभृतस्नानं पुनः पुनः भवता कर्तव्यम् एवं यज्ञाः प्रवर्तन्ताम् एवमेव अवभृतस्नानं कृत्वा नमस्कृत्य आशीर्वादान् प्राप्नुहि अनुगृहीतोऽस्मि ततः पितामह अभिवादये इति भीष्मं वदते तदनन्तरं ये हि पौत्र एवमेव ते बुद्धिप्रशमनं भवतु पूर्वं तव बुद्धिः अन्यथा आसीत् इदानीं तु तव बुद्धिः प्रसन्ना वर्तते एवमेव प्रसन्ना तिष्ठतु बुद्धिप्रशमनम् अनुगृहीतोऽस्मि ततः शकुनिं वन्दते मातुला अभिवादये वत्सा शकुनिः वदति एवमेव क्रतून् सर्वान् समानीयात्तदक्षिणान् राजसूये नृपान् जित्वा जरासन्ध इवानया एवमेव सर्वान् क्रतून् समानि आत्तदक्षिणान् सर्वान् क्रतून् समानीय राजसूयं यज्ञं कृत्वा सर्वान् नृपान् जित्वा यथा जरासन्धः पूर्वं सर्वान् राज्ञः आनीतवान् कारागृहे क्षिप्तवान् तथा त्वमपि कुरु
अहो आशीर्वचनेपि शकुनिः उद्योगं जनयति। एष शकुनिः आशीर्वादकालेपि अन्यत् किमपि मनसि कृत्वा तस्मै एवमेव बोधयति। शकुनिः स्वबुद्धिं न परिवर्तयति। अभो प्रियविरोधः खल्वयं क्षत्रियकुमारः। ये अस्य प्रियाः त एव अस्य विरोधिनः। प्रियविरोधः खलु अयं क्षत्रियकुमारः दुर्योधनः। वयस्य करणात् गुरुजनप्रणामावसाने प्राप्तक्रमम् उपभुज्यतां वयस्य विस्रम्भः। कर्णस्तु वयस्य मित्रम्, अतः तस्मै वन्दनं न कर्तव्यं, तस्य आलिङ्गनं कर्तव्यम्। अतः वदति वयस्य कर्णात् गुरुजनप्रणामावसाने गुरुजनेभ्यः प्रथमं वन्दनं कर्तव्यं, तस्य समाप्तिः जाता। अतः प्राप्तक्रमम् उपभुज्यतां वयस्य विस्रम्भः। विस्रम्भः विश्वासः, यथेच्छं प्रवर्तनं, सलिगे इति कन्नड भाषायां कथ्यते विस्रम्भः। तदनुसारेण आलिङ्गनं कुरु इति। गान्धारी मातः कृतौ व्रतैस्ते तनुगात्रमेतत् सोढुं बलं सोढुं शक्ष्यति। शिक्ष्यसि इति वर्तते। शिक्ष्यसि पीडयामि अन्तस्त्वनामन्त्रेण दर्शयामि राजर्षि धीरात् वचनात् भयं मे। तव एतत् गात्रम् एतत् शरीरं क्रतुव्रतैः यज्ञकाले व्रतानि कर्तव्यानि। एकदा एव भोक्तव्यम्, एतादृशमेव भोक्तव्यम् इत्यादि व्रतानि सन्ति। तादृशव्रतानां कारणात् शरीरे तानवं जातं, तनुत्वं जातं। तिन् इति आङ्ग्लभाषायां कथ्यते, तनुत्वं जातम्। अतः बलं सोढुं शिक्ष्यसि अथवा शक्ष्यसि, त्वं शक्नोषि। पीडयानि, तव आलिङ्गनं क्रियते चेत् तव पीडा भवति। अन्तस्तु अनामन्त्र्य न दर्शयामि, कदापि धैर्यं कृत्वा यथा अन्यैः साकं क्रियते तथा त्वया सह न करोमि, दर्शनं न करोमि। किमर्थमिति चेत् राजर्षि धीरात् वचनात् भयं मे। राज्ञां समीपे सर्वदा जागरूकतया प्रवर्तितव्यम्। यदि विस्रम्भः वर्तते, विश्वासः वर्तते इति किमपि कोपकारणं भवति, तदानीं तेषां वचनमेव अन्यथा भवति। अतः भयं मे, अतः एतदेव करोमि। एवमेव ते बुद्धिरस्तु इति वदति दुर्योधनः। सर्वदा एतादृशीं बुद्धिमेव रक्षायति। द्रोण पुत्र दुर्योधन एष महेन्द्रप्रियसखो भीष्मको नाम भवन्तं सभाजयति। तत्र बहवः राजानः आगताः यज्ञार्थं। सर्वे नृपाः आहूताः, बहवः आगताः। एकैकः अपि राजा समाप्तयज्ञं दुर्योधनं सम्भावयितुम् इच्छति। तस्मै उपहारं दत्वा, उपदां दत्वा आनन्दयितुम् इच्छति। अतः एकः आगतः, एष महेन्द्रप्रियसखः भीष्मको नाम राजा भवन्तं सभाजयति। स्वागतम् आर्याय, अभिवादये। पौत्र दुर्योधन एष दक्षिणापथ परिघभूतः भूरिश्रवाः नाम भवन्तं सभाजयिष्यति। अन्यः राजा भूरिश्रवाः इति, सः दक्षिणापथे शास्ति। अतः सः आगतः, सः भवते सभाजनं करोति, स्वीकुरु। स्वागतमार्याय। द्रोणः वदति, पुत्र दुर्योधन भवतो यज्ञं सभाजयता
वासुभद्रेण प्रेषितो अभिमन्युः भवन्तं सभाजयति। तत्र वासुभद्रः इति कृष्णः, वासुदेवः वासुभद्रः इति कृष्णस्यैव नामनि। तत्र द्वौ भ्रातरौ, एका सोदरी च, वासुभद्रः बलभद्रः सुभद्रा इति। अतः वासुभद्रेण, वासुभद्रः न आगतः, कृष्णः न आगतः, किन्तु भवन्तं सभाजयितुम् अभिमन्युं प्रेषितवान्। वासुभद्रेण प्रेषितः अभिमन्युः भवन्तं सभाजयति। तत्र को विशेषः इति चेत् एतत् मनसि धारणीयं। यदा पाण्डवाः वनं प्रति गताः, 12 वर्षपर्यन्तं, 13 वर्षे अज्ञातवासः, 13 वर्षपर्यन्तं वर्तितव्यं, तदा अभिमन्योः रक्षा दुर्योधनेन कृता। दुर्योधनस्य समीपे सः शिक्षां प्राप्नोति स्म, कृष्णस्य समीपे शिक्षां प्राप्नोति स्म। सुभद्रा कृष्णस्य स्वसा खलु, अतः कृष्णस्य समीपे शिक्षां प्राप्नोति स्म। सः अभिमन्युः अत्र दुर्योधनयज्ञाय प्रेषितः सभाजनं कर्तुम्। वत्स दुर्योधन, एष जरासन्धपुत्रः सहदेवो भवन्तम् अभिवादयति। सहदेवः इति पाण्डवानां मध्ये वर्तते, सः न, अपि तु जरासन्धस्य पुत्रस्य नामापि सहदेवः इति। जरासन्धपुत्रः सहदेवः भवन्तम् अभिवादयते। ये हि वत्स पितृसदृशपराक्रमो भव। एतत् सर्वराजमण्डलं भवन्तं सभाजयति। अनुगृहीतोऽस्मि भोः, किन्नु खलु समागते सर्वराजमण्डले विराटो नागच्छति? सर्वे राजानः आगताः, येभ्यः आह्वानं दत्तं ते सर्वे राजानः आगताः, विराटस्तु नागतः। किं कारणम्? प्रेषितोऽस्य मया दूतः शङ्के पथि वर्तते इति। अस्य विराटस्य कृते दूतः मया प्रेषितः। सः प्रायशः आगच्छन् पथि मार्गे वर्तते इति चिन्तयामि। दुर्योधनः वदति, इदानीं सर्वमपि कार्यं समाप्तं। गुरुः द्रोणाचार्यः वर्तते, तस्य या इष्टा दक्षिणा सा दक्षिणा दातव्या इति कृत्वा वदति दुर्योधन, भो आचार्य, धर्मे धनुषि चाचार्य प्रतिगृह्यतां दक्षिणा। त्वं न केवलं धनुषि आचार्यः, धर्मे च आचार्यः। धर्ममपि बोधितवान् से, धनुर्विद्यामपि बोधितवान्। धर्मे धनुषि चाचार्यः प्रतिगृह्यतां दक्षिणा। या दक्षिणा अपेक्षिता वदतु, अहं दास्यामि। दक्षिणे ते भवतु भवतु, व्यपश्रयिष्ये तावत् भवन्तं। दक्षिणां ददासि इति वदसि खलु, इदानीं प्रतारणया वञ्चनया त्वत्तः किञ्चित् गृह्णामि। त्वं दक्षिणां ददामि इति वदतु, अतः यदपेक्षितं तद् वदिष्यामि। व्यपश्रयिष्ये तावत्। दुर्योधन, कथम् आचार्योऽपि व्यपश्रयिष्यते? स्वशिष्यम् आचार्यः कदापि मार्गान्तरेण तस्मात् किमपि गृहीतुम् इच्छति किम्? भीष्मः वदति, भोः, किं नु खलु प्रयोजनं यदा पीतस्सोमो बाल्यदत्तो नियोगात् छत्रच्छाया सेव्यते ख्यातिरस्ति। किं तद्द्रव्यं, किं फलं, को विशेषः क्षत्राचार्यो
यत्र विप्रो दरिद्रः। त्वया विशालं राज्यं प्राप्तं, महती संपत् प्राप्ता, यदि तव गुरुः ब्राह्मणः दरिद्रः भवति, तव संपदा किं प्रयोजनम्? तादृशस्य राज्ञः संपदा किं प्रयोजनम्? यः गुरुः वर्तते तस्य दारिद्र्यमेव न अपहृतम् इति चेत् त्वया किं किं कृतं? पीतः सोमः, सोमरसः पीतः यज्ञकाले, बाल्यदत्तः नियोगात् छत्रच्छाया सेव्यते, श्वेतच्छत्रच्छायायां त्वम् उपविशसि, ख्यातिरस्ति, प्रसिद्धिः अस्ति, किं तद्द्रव्यं? वयं तव समीपे वर्तमानमपि कोऽर्थः तस्य? किं फलं तस्य? किं तद्द्रव्यं? किं फलं? को विशेषः? क्षत्राचार्यो यत्र विप्रो दरिद्रः। क्षत्रियस्य आचार्यः भूत्वा यः विप्रः अस्ति तस्य दरिद्रता वर्तते चेत् एतादृशद्रव्येण किं प्रयोजनं भोः? आज्ञापयतु भवान् किमिच्छति, किम् अनुतिष्ठामि, यत्किमपि भवतु, मम शक्त्या सर्वमपि साधयिष्यामि, किम् अनुतिष्ठामि, आज्ञापयतु। पुत्र दुर्योधन कथयामि, तदनेपि साक्षात् न वदति। तस्य मनसि किं वर्तते? दक्षिणारूपेण राज्यार्थं पाण्डवेभ्यः प्रयच्छ इति अस्मिन् सन्दर्भे उक्त्वा तस्मात् वचनं गृहीतव्यम् इति। तद् वदामि चेत् दुर्योधनः किं कुप्यते इति मनसि वर्तते। कथयामि, किमिदानीं भवता विचार्यते? इदानीम् एवं मया प्रतिज्ञा कृता दक्षिणां स्वीकुरु इति। इदानीमपि दुर्योधनः एतत् न जानाति यत् सः पाण्डवेभ्यः अर्धराज्यं देहि इति वदति इति। सः चिन्तयति विशाला भूमिः अपेक्षते, भवनम् अपेक्षते इत्यादिकं किमपि पृच्छति। किमर्थं चिन्त्यते? किमिदानीमपि भवता विचार्यते? प्राणाधिकोऽस्मि, भवता च कृतोपदेशः, शूरेषु यामि गणनां, कृतसाहसोऽस्मि, स्वच्छन्दतो वद, किमिच्छसि, किं ददानि, हस्ते स्थिता मम गदा, भवतश्च सर्वम्। दुर्योधनः कथं भाषते? प्राणाधिकोऽस्मि, त्वया शिष्ये कीदृशं वात्सल्यं दर्शितम् इति चेत् प्राणेभ्यः अपि अहं तव अधिकः अस्मि, प्राणाधिकोऽस्मि, भवता च कृतोपदेशः, भवान् मह्यं सर्वम् उपदेशं कृतवान्, इदानीं शूरेषु गणनां यामि। प्रपञ्चे कः शूरः इति प्रश्नः भवति चेत् दुर्योधनः इति गणयन्ति। शूरेषु यामि गणनां, कृतसाहसोऽस्मि, बहूनि साहसकार्याणि मया कृतानि, तस्मात् हे गुरो स्वच्छन्दतो वद, तत्र दाक्षिण्यं न कर्तव्यं, यद् अपेक्षितं तदुच्यतां, स्वच्छन्दतो वद, किमिच्छसि, किं ददानि, हस्ते स्थिता मम गदा, यदि साधयित्वा आनेतव्यं तदपि कर्तुं शक्नोमि, हस्ते स्थिता मम गदा, भवतश्च सर्वं, सर्वमपि मम सर्वस्वमपि दातुं सिद्धः, वद किमपेक्षसे। कथं? पुत्र ब्रवीमि खलु तावत्, बाष्पवेगस्तु मां बाधते, ब्रवीमि किन्तु कण्ठः गद्गदः भवति, यत् अपेक्षितं तद् वक्तुं न शक्यते। किमर्थमिति चेत् मम शिष्यः एवम् औदार्येण यदिच्छसि तद्वद ददानि इति वदति। अतः चक्षुषोः बाष्पवेगः भवति, बाष्पाः पतन्ति, अतः कण्ठः गद्गदायते,
वदिष्यामि वदिष्यामि सर्वे कथम् आचार्योऽपि बाष्पमुत्सृजति अन्ये सामान्यजनाः तथा कुर्वन्ति आचार्यः द्रोणः तस्यापि एतादृशी भावनायाः औत्कण्ठ्येन तस्यापि कण्ठः गद्गदः भवति खलु पौत्र दुर्योधन अफलस्ते परिश्रमः त्वया परिश्रमः कृतः गुरोः अनुनयाय किन्तु सः न वदति तस्मात् अफलस्ते परिश्रमः दुर्योधनः चिन्तयति यथा शास्त्रं प्रतिज्ञा कर्तव्या तदानीमेव मम गुरुः स्वेच्छां वदति तावत्पर्यन्तं वक्तुं सः चिन्तापरः वर्तते तस्मात् वदति कोत्र जेतु महाराजः आपस्तावत् शीघ्रं जलम् आनय यदाज्ञापयति महाराजः जेतु महाराजः इमा आपः आनय कलशं गृहीत्वा भो आचार्य अश्रुपातोचिष्टस्य क्रियतां शौचम् इदं बाष्पवेगेन अश्रुवेगेन मुखे कलङ्कः भवति तस्मात् एतेन उदकेन शौचं क्रियताम् भवतु भवतु मम कार्यक्रियैव मुखोदकमस्तु एतादृशं मुखोदकं नापेक्षितं यदि यत् कार्यम् अहं वदिष्यामि तत् क्रियते चेत् तदेव मुखोदकं भविष्यति कार्यक्रिया एव मुखोदकम् हा अधिक यदि विमृशसि पूर्वजिह्मतां मे यदि च समर्थयसे न दास्यसि इति शरशतकठिनं प्रयच्छ हस्तं सलिलमिदं करणं प्रतिग्रहाणाम् हे गुरो यदि मम पूर्वजिह्मतां पूर्वं मम बुद्धिः वक्रा आसीत् तां वक्रतां यदि स्मरसि यदि विमृशसि यदि च समर्थयसे न दास्यति इति अहं याचे एषः ततः न दास्यामि इति वदति इति यदि त्वं समर्थयसे इति चिन्तयसि शरशतकठिनं हस्तं प्रयच्छ पुरस्तात् देहि तत्र सलिलं क्षिप्त्वा अहं प्रतिज्ञां करोमि सलिलमिदं करणं प्रतिग्रहाणां भवता यत् क्रियते तदहं करिष्याम्येव इति सर्वेषां पुरस्तात् प्रतिज्ञां करोमि द्रोणः हन्त लब्धो मे हृदये विश्वासः इदानीम् एवं यदि अयं प्रतिजानीते तदा मया उच्यमानम् अयं करिष्यत्येव हृदये विश्वासः लब्धः पुत्र श्रूयताम् येषां गतिः क्वापि निराश्रयाणां संवत्सरैः 12 न दृष्टा त्वं पाण्डवानां कुरु संविभागम् येषा च भिक्षा च दक्षिणा च मम दक्षिणा च ते तव भ्रातरः तेषां गतिः निराश्रयाणां तेषां गतिः 12 संवत्सरैः केनापि न ज्ञायते क्वापि वने क्वापि कानने वसन्ति तेषां पाण्डवानां त्वं संविभागं कुरु न्यायानुसारी विभागः संविभागः तं संविभागं त्वं कुरु मह्यं किमपि न दातव्यम् अहं किमपि नापेक्षे यदि तव भ्रातृभ्यः तेषां राज्यं त्वं दास्यसि तदेव मम दक्षिणा मम भिक्षा एषा च भिक्षा मम दक्षिणा च शकुनेः महान् कोपः जायते शिष्यः इति अयं विनयं दर्शितवान् तम् अवकाशं लब्ध्वा अयं गुरुः
वञ्चनां कर्तुम् इच्छति स्वस्मै यदपेक्षितं तद् याचितव्यं तद् तिरस्कृत्य पाण्डवेभ्यः राज्यं देहि इति वदति मा तावद्भोः न युक्तमेतत् उपन्यस्तस्य शिष्यस्य विश्वस्तस्य च गौरवे यद् अप्रस्तुतमुत्पाद्य युक्तेयं धर्मवञ्चना अयं शिष्यः उपदिष्टः उपदेशं प्राप्तवान् विश्वासं दर्शितवान् अप्रस्तुतं भ्रातृभिः साकं राज्याध्यस्य दानं सः अप्रस्तुतः विषयः द्रोणः यदपेक्षते तत् याचतां तद् दास्यते तद्विहाय पाण्डवेभ्यः अर्धराज्यं दातव्यम् इति संविभागः क्रियतामिति इयं धर्मवञ्चना धर्मरूपा वञ्चना युक्ता अयुक्ता इयं द्रोणस्यापि कोपः कथं धर्मवञ्चनेति मा तावद्भोः गान्धार विषय विस्मिता शकुने गान्धार राज्येन विस्मिता गर्विता हे शकुने मा तावद्भोः त्वदनार्य भावात् सर्वलोकम् अनार्यमिति मन्यसे स्वयं यः अनार्यः सः सर्वं लोकम् अनार्यं मन्यते स्वयं यः चोरः सः सर्वं लोकं चोरं मन्यते एवं त्वम् अनार्यः सन् मयि अनार्य बुद्धिम् आरोपयसि हन्त भोः भ्रातॄणां पैतृकं राज्यं दीयतामिति वञ्चना किं वरं याचितैर्दत्तं बलात्कारेण तैर्हृतं तेषां पैतृकम् इदं राज्यं पितुः प्राप्तं पैतृकम् तद्राज्यं तेभ्यः दीयतामिति वदामि एषा वञ्चना भवति किम् याचितैः दत्तं यदा ते याचन्ते तदानीं तेभ्यो दत्तं किं वरम् आहोस्वित स एव आगत्य बलात्कारेण हरिष्यन्ति चेत् तद्वरं वा किं वरं त्वमेव वद कथं बलात्कारेण नाम किं दुर्योधनस्य उपरि बलात्कारं कृत्वा ते राज्यं हरिष्यन्ति भीष्मः वदति पौत्र दुर्योधन अवभृतस्नानं मात्रमेव खलु तावत् मित्रमुखस्य शत्रोः शकुनेः वचनं न श्रोतव्यम् शकुनिः मित्रमुखः किन्तु अन्तःशत्रुः तस्य शकुनेः वचनं न श्रोतव्यम् अवभृतस्नानम् इदानीं कृतवान् अतः एतादृशानां दुष्टानां वचनं न त्वया श्रोतव्यम् पश्य पौत्र यत् पाण्डवाः द्रुपदराजसुता सहायाः कान्ताररेणु परुषाः पृथ्वीं भ्रमन्ति यत् त्वञ्च तेषु विमुखः त्वयि ते च वामाः तत्सर्वमेव शकुनेः परुषावलम्बः किमर्थं पाण्डवानां कौरवाणां च शत्रुत्वं जातं तत्र कारणं शकुनिः पाण्डवाः द्रुपदराजसुता द्रौपदी सहिताः कान्ताररेणुपरुषाः कान्तारमिति यत्र किमपि न रोहति तादृशः भूमिः तादृशी भूमिः कान्ताररेणुपरुषाः पृथ्वीं भ्रमन्ति यत् त्वञ्च तेषु विमुखः त्वयि ते च वामाः एवं शत्रुत्वमे जातं तत्सर्वमेव शकुनेः परुषावलेपः शकुनेरेव कारणात् तव पाण्डवानां च द्वेषः समुत्पन्नः भवतु एवं तावदाचार्य पृच्छामि आचार्य भवान् तु पाण्डवानां पक्षपाततः एवं ब्रवीषि भवन्तम् एकं विषयं पृच्छामि पुत्र कथय
यत्पुरा ते सभा मध्ये राज्ये माने च धर्षिता बलात्कार समर्थैस्तैः किं रोषो धारितस्तया। पुरा द्रौपद्याः मानभंग समये सभा मध्ये ते राज्ये च माने च धर्षिताः मया। यदि तेषां बलं स्यात् बलात्कार समर्थाः यदि ते भवेयुः किमर्थं तैः रोषः धारितः किमपि ते न कृतवन्तः किमर्थं तस्मात् ते बलात्कारं कर्तुं न शक्ताः। द्रोणः वदति अत्रेदानीं धर्मच्छलेन वञ्चितो द्यूताश्रयवृत्तिः युधिष्ठिरः प्रष्टव्यः। अस्य प्रश्नस्य उत्तरं युधिष्ठिरः प्रष्टव्यः। युधिष्ठिरः तदा भवन्तं मारयितुम् उत्थितं भीमसेनं रुरोध। युधिष्ठिरस्य कारणात् भीमार्जुनौ तदानीं स्थितौ। सः तस्मात् युधिष्ठिरः प्रष्टव्यः। येन भीमस्तवास्तम्भं तुलयन्नेव वारितः यद्येकस्मिन् विमुक्तः स्यात् नास्मान् शकुनिराक्षिपेत्। सभास्तम्भमेव उत्पाट्य भीमः शकुनिं कर्णं दुर्योधनं हन्तुम् उद्यतः किन्तु युधिष्ठिरेण वारितः। यदि एकस्मिन् विमुक्तः स्यात् यथेच्छं कुरु इति यदि युधिष्ठिरः अवदिष्यत् तर्हि अद्य शकुनिः अत्र न अभविष्यत् अस्मान् न आक्षिपेत् नास्मान् शकुनिराक्षिपेत्। भीमः वदति भीष्मः वदति अन्यत् प्रस्तुतम् अन्यदापतितम्। आरम्भः केवलं दक्षिणायै कृतः किन्तु अन्यत् प्रस्तुतम् अन्यदापतितम्। भो आचार्य कार्यमत्र गुरुतरं न कलहः दुर्योधनेन कलहः न कर्तव्यः। नात्र मात्र कदर्थनं कार्यं कलह एव भवतु। प्रसीदत्व आचार्यः पश्य पौत्र ये दुर्बलाश्च कृपणाश्च निराश्रयाश्च त्वत्तश्च शर्म मृगयन्ति न गर्वयन्ति ज्येष्ठो भवान् प्रणयेन त्वयि ते कुटुम्बे तान् धारयिष्यसि मृगैः सह वर्तयन्तु। ते दुर्बलाः पाण्डवाः कृपणाः निराश्रयाः त्वत्तः सुखं मृगयन्ति गर्वं न कुर्वन्ति। त्वम् इदानीं ज्येष्ठः श्रेष्ठः त्वयि ते कुटुम्बे प्रणयिनः ते यदि अरण्ये वसन्ति तव अकीर्तिः भवति खलु। तथा वर्तयन्तु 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 इति शकुनिः भो कर्णः वदति भो आचार्य अलम् अमर्षेण दुर्योधनोऽपि न वा। कर्णः अतीव उत्तमं वचनं वदति। हितमपि परुषार्थं रुष्यति श्राव्यमाणः। एषः स्वभावः दुर्योधनस्य। हितमपि परुषार्थं रुष्यति श्राव्यमाणः वरपुरुषविशेषं नेच्छति स्तूयमानम्। राज्ञाम् एष स्वभावः। तेषां पुरस्तात् अन्यस्य शौर्यम् अन्यस्य बलं वर्ण्यते चेत् ते न सहन्ते। विद्वांसः अन्यस्य विदुषः वैदुष्यं यदि जनाः वर्णयन्ति तत् न सहन्ते। एवम् अयं दुर्योधनः गतमिदम् अवसानं रक्षतां शिष्यकार्यं गजैव बहुदोषः मार्दवेनैव आह्यः। गजस्य शक्तिः अतीव अधिका। तत्र अनुनयेन मार्दवेन सः यत्र अपेक्षितं तत्र नेतव्यः। बलेन नेतुं शक्यते प्रयत्यते चेत् तदानीं विरुद्धः भवति। एवमेव अयं दुर्योधनः।
वत्सा कर्ण तेजस्वी ब्राह्मण्यं काले सम्बोधितोऽस्मि। ब्राह्मण्यं कीदृशम् इति चेत् यदि कश्चित् तिष्ठत्वं कलहः मास्तु इति वदति चेत् तत् सोढुं न शक्यते। अतः मया तथा उक्तं। काले त्वया उपदेशः कृतः। येषोऽहं भवच्छन्दम् अनुवर्ते। यथा भवता उक्तं तथैव मृदुलया वाचा दुर्योधनम् अनुनेतुं प्रयतिष्ये। पुत्र दुर्योधन, अहं तव प्रभावी ननु? त्वं मम शिष्यः, मम प्रभावः त्वयि अस्ति खलु, मम वचनं श्रोष्यसि खलु? भीष्मः अपि वदति एष इदानीं मार्गेण आरब्धः, बुद्धेन मार्गेण। सान्त्वं हि नाम दुर्विनीतानाम् औषधः। ये दुर्विनीताः भवन्ति, कदापि कस्यापि अन्यस्य वाचं न शृण्वन्ति, तेषां विषये सान्त्ववचनमेव औषधं भवति। न ममैव कुलस्यापि मे भवान् प्रभुः। मयि भवतः प्रभावः, त्वं मम प्रभुः इत्येतावदेव न, मम समस्तस्य वंशस्य भवान् प्रभुः। गुरो, एतत् तव इव युक्तं न तत्पुत्र। त्वं वञ्चसे यदि मया न तवत्र दोषः। त्वां पीडयामि यदि वस्तु तवैष लाभः। भेदाः परस्परगता हि महाकुलानां धर्माधिकारवचनेषु शमी भवति। यदि मया वञ्चसे, यदि गुरुः वञ्चयितुमपि इच्छति, तदा शिष्यस्य श्रेयः उद्दिश्य एव करोति, अन्यथा न करोति। त्वां पीडयामि यदि, तदापि तव एव लाभः भविष्यति। गुरुः शिष्यं पीडयति चेत् निद्रां मा कार्षीः जागृहि अद्य पठ रात्रौ गुरुः निर्बध्नाति चेत्, पीडयति चेत् शिष्यं, सा पीडा अपि शिष्यस्य लाभाय भवति। अतः भेदाः परस्परगता हि महाकुलानां धर्माधिकारवचनेषु शमी भवन्ति, शान्ताः भवन्ति। तथैव अत्रापि भवतु भोः। तेन हि समर्थयितुम् इच्छामि। मम आप्तैः साकं समालोचनं कृत्वा ततः प्रतिज्ञां करोमि इति। पुत्र, केन समर्थयितुम् इच्छसि? भीष्मेण, कर्णेन, कृपेण, केन? किं सिन्धुराजेन, जयद्रथेन, किं द्रौणिना, आफो विदुरेण सार्धं, पित्रा, स्वमात्रा? वद पुत्र, केन समर्थयितुम् इच्छसि? तैः साकं समालोचनं कृत्वा एतेषु केन साकं समालोचनं कृत्वा प्रतिज्ञां कर्तुम् इच्छसि तद्वद। नहि मातुलेन, मातुर्भ्राता तु मातुलः, शकुनिना साकं समालोच्य वदिष्यामि। शकुनिना अन्त विपन्नं कार्यं। यदि शकुनिना समालोचयिष्यति तर्हि अस्य कार्यस्य विघ्नः एव भविष्यति, विपन्नं कार्यं। मातुला इतस्तावत्, वयस्या कर्ण इतस्तावत्, भवतु एवं तावत् करिष्ये। वत्सा गान्धारराजा इतस्तावत्, शकुनिं गान्धारराजा इति वदति। गान्धारराजा इतस्तावत्, अयमस्मि वत्सा। क्रोधप्रायं वयोजीर्णं क्षन्तव्यं वटुचापलम् अस्य रूक्षस्य वचसः परिष्वङ्गः शमीक्रिया। शकुनिनापि साकं सन्धानं कर्तुम् इच्छति द्रोणः। किं करोमि? वयः जीर्णं, मम वृद्धत्वं वर्तते। वृद्धत्वकाले सर्वदा मनः क्रोधप्रायं भवति। तस्मात् वटुचापलेन मया यदुक्तं तत् क्षन्तव्यं भो, क्षमा करणीया त्वया।
अस्य रुक्षस्य वचसः परिष्वङ्गः आलिङ्गनं प्रतिक्रिया भवति। त्वं माम् आलिङ्ग। दुर्योधनस्य मनसि कमपि विरोधं न उत्पादय। भीष्मः आत्मगतं वदति, एष शिष्यस्य वात्सल्यात् शकुनिं याचते गुरुः, एवं सान्त्वीकृतोऽक्येषः नैव मुञ्चति जिह्मताम्। यद्यपि गुरुः एवं शकुनिं याचते, किमर्थं शिष्यस्य वात्सल्यात्, दुर्योधने यद्वात्सल्यं वर्तते तत्कारणात् शकुनिं याचते। एवं सान्त्वीकृतोऽपि एषः शकुनिः वक्रतां न जहाति, नैव मुञ्चति वक्रताम्। शकुनिः, अहो शठः खलु आचार्यः, स्वकार्यलोभात् मां सान्त्वयति, तस्य कार्यम् इदानीम् अपेक्षितं, तदर्थं मया साकं स्नेहं दर्शयति आचार्यः। सर्वे परिक्रम्य उपविशन्तु। तदानीं तत्र अन्यत्र दुर्योधनः, शकुनिः, कर्णः इति त्रयः एकत्र उपविष्टाः। तयोः सम्भाषणं प्रवर्तते। मातुला, पाण्डवानां राज्यार्थं प्रति को निश्चयः? न दातव्यमिति मे निश्चयः। दातव्यमिति वक्तुम् अर्हति मातुलः। दुर्योधनोऽपि मृदुः भूत्वा वदति, दातव्यम् अर्धराज्यमिति त्वया उच्यतां, दास्यामि। यदि दातव्ये राज्ये किमस्माभिः सह मन्त्रयसे? यदि राज्य अर्धराज्यं दातुम् इच्छसि, अस्माभिः साकं मन्त्रणं किमर्थं? व्यर्थं तत्। ननु सर्वमेव दीयतां, न राज्यार्धं समस्तं राज्यं दीयताम्। वयस्य अङ्गराज, भवान् इदानीं न किञ्चिदाह, किमपि अनुक्त्वा मौनम् आश्रयसि, किमर्थं? तव अभिप्रायः कः इति कर्णं पृच्छति। इदानीं किमपि दास्यामि, किं वदामि अहं? रामेण भुक्तां परिपालिताञ्च सुभ्रातृतां न प्रतिषेधयामि। क्षमाक्षमत्वे तु भवान् प्रमाणम्। संग्रामकालेषु वयं सहायः। श्रीरामस्य भ्रातृप्रेम लोकविदितम्। तेन भ्रातृप्रेम यद्दर्शितं तत् त्वयापि अनुस्रियते चेत् मम विरोधः नास्ति, न प्रतिषेधयामि। किं कर्तव्यं किम् अकर्तव्यम् इति विषये त्वं प्रमाणं यथेच्छसि तथा कुरु। अहं तु तव सखा भूत्वा संग्रामकाले, युद्धकाले यदि माम् अपेक्षसे तदानीं सायुधः अहम् आगमिष्यामि। एतद्विषये मध्ये अहं किमपि न ब्रवीमि। मातुला, बलवत् प्रत्यमित्रो अनुपजीव्यश्च कश्चित् कुदेशः चिन्त्यताम्, तत्र वसेयुः पाण्डवाः। राज्यं दास्यामि, किन्तु कीदृशं प्रदेशं दास्यामि इति चेत् तत्र शत्रवः बहवः तत्र भवेयुः। यत्र किमपि न रोहति, सस्यं न रोहति, तादृशः कुदेशः, कुत्सितः देशः चिन्त्यताम्। तं तेभ्यः दत्त्वा अर्धराज्यं दत्तमिति गुरोः दक्षिणा अर्प्यते मया। तादृशः देशः चिन्त्यताम्, तत्र वसेयुः पाण्डवाः। शकुनि, हन्तभोः, शून्यमित्यभिधास्यामि, कः पार्थात् बलवत्तरः? ऊषरेष्वपि सस्यं स्यात् यत्र राजा युधिष्ठिरः। यदा अर्जुनः धर्मराजेन साकं वर्तते, तादृशस्य अर्जुनस्य शक्त्या कोऽपि देशः शून्यो न भवति। सर्वे जनाः तत्र स्वयम् आगच्छन्ति। ऊषरः मरुभूमिः, मरुभूमौ अपि यदि युधिष्ठिरः पालयति, तत्रापि सस्यं स्वयं रोहति। तस्य धर्मशक्तिः तादृशी वर्तते। तस्मात् कः देशः वक्तव्यः अत्र?
अथेदानीं गुरुकरतल मध्ये तोयमावर्जितं मे श्रुतमयः कुलवृद्धैः यत् प्रमाणं पृथिव्यां तदिदम् अपनयो वा वञ्चना वा यथा वा भवतु नृप जलं तत् सत्यमिच्छामि कर्तुम् मया गुरोः करतले जलम् अर्पितं दास्यामि इति उक्तम् श्रुतमयः कुलवृद्धैः सर्वेषां समक्षं मया उक्तम् तस्मात् अपनयो वा वञ्चना वा यथा वा भवतु अहं मम वचनं सत्यं कर्तुम् इच्छामि इदानीं पश्चात् गत्वा अहं वचनभ्रष्टः भवितुं नेच्छामि अर्धराज्यं दातव्यमेव शकुनिः आलोच्य वदति अनृतवचनान् मोचयितव्यो भवान् ननु राज्यं दास्यामि इत्युक्तं राज्यं दास्यामि इति वद किन्तु तत्र एकं नियमं वन कंडीशन तद्वद तत् सः नियमः तादृशः भविष्यति यदि एवं क्रियते राज्यं दास्यामि इति तत् कर्तुं केनापि न शक्येत तादृशं वदामि अथ किं तेन हि इतस्तावत् अत्र आगच्छ भो आचार्य द्रोणं प्रति वदति भो आचार्य इह अत्र भवान् कुरुराजः भवन्तं विज्ञापयति वत्स गान्धारराजा अविधीयतां यदि पञ्चरात्रेण पाण्डवानां प्रवृत्तिरुपनेतव्या राज्यस्यार्धं प्रदास्यति किल पञ्चानां रात्रीणां समाहारः पञ्चरात्रं पञ्चरात्रेण पाण्डवानां वृत्तान्तः भवता आनेतव्यः यदि तथा भवान् करिष्यति दुर्योधनः राज्यस्यार्धं प्रदास्यति किल समानयतु भवान् इदानीं तान् पाण्डवान् तेषां वृत्तान्तं समानयतु तदनन्तरम् अर्धराज्यस्य प्रदानं मा तावत् भोः द्रोणस्य कोपः आगच्छति एतादृशं नियमं कृत्वा भवान् वदति चेत् कथम् ये कर्तुकामैश्चलनं भवद्भिः संवत्सरैर्द्वादशभिर्न दृष्टाः ते पञ्चरात्रेण मयोपनेयाः परं ह्यदत्तं विशदाक्षरेण भवद्भिः महान् प्रयत्नः कृतः पाण्डवाः क्व वसन्ति इति द्रष्टुं स्पशाः प्रेषिताः गूढचाराः प्रेषिताः तथापि भवद्भिः एतादृशे दीर्घे काले पाण्डवानां प्रवृत्तिः न लब्धा पञ्चरात्रेण मया तेषां वृत्तान्तः आनेतव्यः एतत् कथं शक्यते तस्मात् एतादृशः नियमः मास्तु विशदाक्षरेण स्पष्टाक्षरेण न दास्यामि इति उच्यताम् उभयोः समान एव अर्थः पौत्र दुर्योधन अच्छलो धर्मः वयमपि तावदस्मिन् अर्थे प्रीताः स्मः पश्य पौत्र यत्र छलं वर्तते यत्र वञ्चना वर्तते सः धर्मः न भवति छलेन शकुनिः राज्यार्धप्रदानं निरोद्धुम् इच्छति एतत् मम देष्टम् वर्षेण वा वर्षशतेन तेषां त्वं पाण्डवानां कुरु संविभागम् तस्मात् प्रतिज्ञां कुरु वीर सत्यां सत्या प्रतिज्ञा हि सदा कुरूणां कुरुवंशस्य राज्ञां प्रतिज्ञा सर्वदा सत्या भवति राज्यार्धं दास्यामि इति भवता उक्तम् अतः अर्धराज्यं तेभ्यः दीयताम् संविभागं कुरु वर्षेण वा वर्षशतेन वा कदापि अर्धराज्यं कुरु पञ्चरात्रेण तेषां प्रवृत्तिः उपनेतव्या इति न वक्तव्यम् द्रोणः किन्तु दुर्योधनः वदति एष एव मे निश्चयः मम मातुलेन उक्तं स एव मम निश्चयः अद्य मे कार्यलोभेन
हनुमत्वं गतास्पृह लंघयित्वा अर्णवं येन नष्टा सीता निवेदिता हनुमत अर्णवं लंघयित्वा समुद्रं लंघयित्वा सीता निवेदिता तथैव मम स्पृहा तत्र गता कदा सा निवेद्यते न जानामि तत् कुतो न खलु पाण्डवानां प्रवृत्तिः उपनेतव्या यथा हनुमान् तत्र गत्वा लङ्कां गत्वा सीतायाः वृत्तान्तम् आनीतवान् तथा पाण्डवानां वृत्तान्तः आनेतव्यः कथं करिष्यामि कः मार्गः अस्ति तस्मिन् समये भटः प्रविशति जयतुमहाराजः विराटनगरात् दूतः प्राप्तः विराटः यज्ञार्थं न आगतः खलु अतः सः दूतं प्रेषितवान् शीघ्रं प्रवेश्यत यदाज्ञापयतः जयतुमहाराजः किम् आगतो विराटेश्वरः भटः वदति विषादेनावृतो नोपगच्छति यत्तत् सम्बन्धि सन्निकृष्टं कीचकानां भ्रातृशतं रात्रौ छन्नेन केनापि बाहुभ्यामेव हिंसितं दृश्यते हि शरीराणाम् अशस्त्रजनितो वधः सः भटः वदति विराटः अतीव दुःखे वर्तते तस्मात् आगन्तुं न शक्नोति किं दुःखं किं कारणं रात्रौ छन्नेन केनापि बाहुभ्यामेव कीचकानां भ्रातृशतं नाशितं हिंसितं यथा कौरवाणां भ्रातृशतम् आसीत् तथा कीचकानां भ्रातृशतम् आसीत् सर्वान् शतं कीचकान् कोऽपि रात्रौ बाहुभ्यामेव हतवान् ते अतीव सन्निकृष्टाः किमर्थमिति ते सर्वे विराटस्य पत्न्याः सुदेष्णायाः भ्रातरः तादृश दुःखे वर्तते विराटः तस्मात् अत्र न आगतवान् कथम् अशस्त्रेणेति शस्त्रं विना ते सर्वे हताः इति आचार्य अभ्युपगम्यतां पञ्चरात्रे पाण्डवानां वृत्तान्तम् आनेष्यामि इति अभ्युपगम्यताम् अङ्गीक्रियताम् किमर्थम् भीमसेनस्य लीलैषा सुव्यक्तं बाहुशालिनः नाभिजानन्ति वत्सानां शृङ्गस्थानानि गोवृषाः योऽस्मिन् भ्रातृशते रोषः सतस्मिन् फलितस्य सते यदि शस्त्रं विना केवलं बाहुभ्यामेव शतं कीचकाः हताः भीमसेनस्यैव इयं क्रिया अन्यः कोऽपि कीचकान् हन्तुं न शक्नोति तस्मात् विराटस्य नगरे एव पाण्डवाः वसन्ति इति स्पष्टं ज्ञातं वक्तुं शक्यते पञ्चरात्रेण उत्तरं दातुं शक्यते योऽस्मिन् भ्रातृशते रोषः अस्मिन् कौरव भ्रातृशते यः भीमस्य रोषः आसीत् सः कीचकानां भ्रातृशते फलितः कथं भवान् जानाति कथं पण्डितकूलेषु भ्रान्तानां जात् बालचापदं नाभिजानन्ति बालानां वत्सानां शृङ्गस्थानानि गोवृषाः वत्साः कैव्स् क्वापि गत्वा अल्पैः शृङ्गैः भूमौ खननं कुर्वन्ति गोवृषाः स्ववत्सानां क्रीडां न जानन्ति वा एवमेव अस्माकं पौत्राणां भीमादीनां चेष्टां वयं न जानीमः वा अवश्यं भीम एव तथा कृतवान् तस्मात् पञ्चरात्रेण प्रवृत्तिः दातुं शक्या अभ्युपगम्यताम् इति पूरुषायः इति हन्तः सिद्धं कार्यं पुत्र दुर्योधन अस्तु पञ्चरात्रम् अभ्युपगच्छामि अथ किं यदि भवान् अभ्युपगच्छति अहमपि सिद्धः प्रतिज्ञां करोमि द्रोणः वदति भो भोः यज्ञमनुभवितुम् आगताः राजानः शृण्वन्तु शृण्वन्तु भवन्तः यः अत्र भवान् कुरुराजो दुर्योधनः
न मातुलसहितः यदि पाण्डवानां प्रवृत्तिरुपनेतव्या राज्यस्य अर्धं प्रदास्यति किल धनुपुत्र सर्वेषां राज्ञां प्रत्यक्षे एतत् कृतम् इति दृढयितुं वदति राजानः शृण्वन्तु भवन्तः अयं दुर्योधनः इदानीं प्रतिज्ञां करोति न केवलं दुर्योधनः मातुलसहितः एवम् अङ्गीकारं दत्तवान् ननुपुत्र मया यदुक्तं तत् सत्यं खलु अथ किम् एतत् द्विः त्रिः सम्प्रधार्यतां न एकदा उच्यमानं दृढं न भवति त्रिः उच्यतां द्विः त्रिः सम्प्रधार्यतां निश्चयताम् काले ज्ञास्यामि यदा तादृशः सन्दर्भः भविष्यति तदा किं कर्तव्यम् इति अहं जानामि इति शकुनिः ननु गाङ्गेय आचार्यस्य यदा हर्षो धैर्यमुत्क्रम्य सूचितः शङ्के दुर्योधनेनैव वञ्चमानेन वञ्चितः पौत्रा दुर्योधन अस्ति मया विराट् इदानीं येन केनापि मार्गेण विराटराज्यं प्रति गन्तव्यम् तत्र पाण्डवाः द्रष्टव्याः इति भीष्मस्य चिन्तनं तस्मात् वदति पौत्रा दुर्योधन अस्ति मम विराटेन अप्रकाशं वैरम् अथ भवतो यज्ञम् अनुभवितुम् अनागतः इति पुनः वैरम् तस्मात् क्रियतां तस्य गोग्रहणम् ब्राह्मणार्जवबुद्धे धर्षिता रथशब्देन रोषमेष्यन्ति पाण्डवाः अस्ति तेषां कृतज्ञत्वम् इष्टं गोग्रहणे स्थितम् यदि वयं तत्र गत्वा विराटस्य गाः गृह्णीमः तदा कृतज्ञाः पाण्डवाः विराटस्य साहाय्यार्थं गाः मोचयितुम् आगमिष्यन्ति तदानीं वृत्तिः ज्ञायते सज्जाः खलु रथा वाहः प्रवेशाभिमुखायते रथाः वाहः तत्र गमनाय सिद्धाः ये वेदेव रथैः शीघ्रं क्रियतां तस्य गोग्रहः गदा यज्ञप्रशान्ता च पुनर्मे करमेष्यति द्रोणः वदति तस्मान्मे रथमानयन्तु पुरुषाः शकुनिः वदति हस्ती ममानीयतां मम वाहनं हस्ती गजः आनीयतां भारार्थं वृषमुद्यतैः हयैः युक्तो रथः स्थाप्यताम् हयैः अश्वैः युक्तः ततः मदर्थं स्थाप्यताम् बुद्धिर्मे त्वरते विराटनगरं गन्तुं धनुस्त्वर्यताम् मुक्त्वा चापं यहैव तिष्ठतु भवान् आज्ञाविधेया वयम् पुत्र दुर्योधन आवां तव युद्धे पराक्रमं द्रष्टुमिच्छामि ज्येष्ठौ भवन्तौ अत्रैव तिष्ठताम् वयं युवानः तत्र गमिष्यामः इति वदति चेत् द्रोणः वदति न तथा वयं यद्यपि न योत्स्यावहे आवां यद्यपि न योत्स्यावहे तथापि भवतः पराक्रमं द्रष्टुम् इच्छावः तस्मात् भवद्भिः सह वयम् आवाम् आगच्छामः यदपि रुचितं भवते यदि मम पराक्रमं द्रष्टुमिच्छसि आगच्छतु पश्यतु वत्स गान्धारराजा अस्मिन् गोग्रहणे तव खलु प्रथमरथः त्वं पुरस्तात् गच्छ तव रथः बाणं प्रथमं कल्प इति पञ्चरथ प्रतिज्ञां स्वीकृत्य एते सर्वे विराटनगरं गन्तुं सिद्धाः इति प्रथमः अङ्कः।